शिवभट्टसुतो धीमान् सती देव्यास्तु गर्भजः याचकानां कल्पतरोररिकक्षुहुतासनात् शृङ्गवेरपुराधीशादरामतो लब्धजीविकः नत्वा फणीशं नागेशस्तनुतेऽर्थप्रकाशकं मनोरमोमार्धदेहं लघुशब्देन्दुशेखरम्। लघुशब्देन्दुशेखरग्रन्थस्य कारकप्रकरणस्य अस्माकं संबोधने च इति सूत्रस्य द्वितीयं व्याख्यानम् अयं जनः प्रस्तौति। तत्र अस्माकं संबोधने च एतस्य अतएव विधेयभूतक्रियायाम् एव एतदर्थान्वयः उद्देशतया एतावत्पर्यन्तम् अस्माकं पाठः पूर्वस्मिन् व्याख्याने सम्पन्नः आसीत्। इदानीम् अतएव राजा भवयुद्धस्व राजनयुद्धस्व इति अनयोर्व्यवस्थयैव प्रयोगः। राम मां पाहि इत्यादौ च अभिमुखी भवत रामनाद्युद्देशक प्रवर्तनाविषयो रक्षणम् इति योधः इत्यादि पाठः इदानीम् आरभ्यते। तत्र संबोधनं ज्ञाते एव भवति। अतएव अयं यः प्रयोगः कथयन्ति राजा भवयुद्धस्व राजनयुद्धस्व अनयोः प्रयोगयोः व्यवस्थया इति तात्पर्य नियमतः प्रयोगः। कुत्र अस्माकं संबोधनस्य प्रयोगः, कुत्र संबोधनसंज्ञकशून्यस्य प्रथमान्तस्य राजा इत्यस्य संबोधनस्य राजन इत्यस्य अस्मिन् वाक्ये प्रयोगः। यदा अस्माकं राजत्वेन राजा ज्ञातः तदा अस्माकं भवति हे राजन् अयं खलु प्रयोगः। यदा अस्माकं राजत्वेन राजा न ज्ञातः इदानीं राजत्वेन तेन भवितव्यं वर्तते, तदानीम् अस्माकं किं भवेत्? तदानीं संबोधनशून्यस्य प्रथमान्तस्य प्रयोगः भवति। कुतः? यतो हि अस्माकं संबोधनम् अतएव एतस्याः पंक्तेः अर्थः तत्र संबोध्यतावच्छेदकरूपेण संबोध्यस्य यत्र सिद्धिः तत्रैव संबोधनविभक्तिस्वीकारादेव इति अतएव एतस्याः पंक्तेः अर्थः। तथा च अत्र संबोध्यतावच्छेदकरूपेण यत्र अस्माकं संबोध्यः ज्ञातः, एकः संबोध्यः भवति खलु, एकः संबोधयिता भवति। संबोध्यः स खलु उच्यते
यस्य आकरणं भवति, आवाहनं भवति, आमन्त्रणं भवति, सः पदार्थः अस्माकं सम्बोध्यः। यः आमन्त्रयति, आकारयति, आवाहयति, स अस्माकं सम्बोधयिता। तत्र सम्बोधयिता सम्बोध्यः यः पदार्थः येन रूपेण जानाति तेनैरूपेण तस्य सम्बोध्यस्य किं करोति, उच्चारणं करोति, तादृशशब्दस्यैव तेन प्रयोगः क्रियते। अतः सम्बोधनविभक्तिः तत्र अस्माकम् अनुवादिका। तत्र पूर्वस्य ज्ञातस्य पुनः शब्दान्तरेण कथनम् इति अनुवादः। अतः एतादृश स्थले यत्र अस्माकम् अयं यः प्रयोगः वर्तते, अस्माकं टीकाकृतिभिः अस्य प्रयोगस्य मूलग्रन्थः राजा भवयुद्धस्व। अस्य प्रयोगस्य मूलग्रन्थः कः? तादृश राजा भवयुद्धस्य एतादृश प्रयोगी मूलं किं वर्तते? तदानीम् आचार्याः टीकाकृतिभिः लिख्यते। अस्माकं रामायणे वाल्मीकिये अयोध्याकाण्डे चित्रकूट गमनप्रसंगे रामं प्रति समागतं भरतं प्रति रामवाक्ये एवं प्रथमान्तत्वेन प्रयोगः वर्तते। यथा अस्माकम् उदाहरणरूपेण तत्र लिखितं त्वं राजा भव भरत, स्वयं नराणां वन्यानाम् अहमपि, राट मृगाणां गच्छ त्वं पुरः अवरम् अद्य, सम्प्रहृष्टः संहृष्टः त्वहमपि दण्डकान् प्रवेक्ष्ये इति अस्माकं भगवान् रामः अनुजं भरतं प्रति राजा भव इति त्वं राजा भव इति प्रयोगः कृतः। एतावता अत्र राजा इति शब्दस्य अस्माकं भगवता प्रयोगः रामचन्द्रेण कृतः वर्तते। तेन वयं जानीमः यत्र राजात्वेन ज्ञानं नास्ति पूर्वतः तत्र सम्बोधनं न भवति। एतन्मूलकोऽयं प्रयोगः अस्माकं राजा भवयुद्धस्य इत्यत्र यदा राजपदार्थत्वेन ज्ञातः नास्ति तर्हि आदौ राजा भव कथयन्ति। कस्यांचित् सेनायां कश्चन राजा आसीत्, स युद्धकाले मृतः। तस्य या राजपुत्रः तं प्रति इदं वाक्यं वर्तते, राजा भव ततः त्वं युध्यस्व इति वाक्यं वर्तते। तस्मात् इदानीं सः पूर्वं राजतां संपन्नतां प्रति गच्छेत। राजत्वेन पूर्वं ज्ञातं भवेत्, तदनन्तरं राजत्वेन तस्य आवाहनं भविष्यति, आमन्त्रणं भविष्यति। अतः अत्र अस्माकं सम्बोधनविभक्तभिन्नस्य प्रथमान्तस्य राजा एतस्य प्रयोगः कृतः। राजन् युद्धस्व इत्यत्र अस्माकम्
अत्र राजात्वेन ज्ञातः पदार्थः वर्तते पूर्वतः एव, अतएव अत्र अस्माकं संबोधन विभक्त्यन्तस्य प्रयोगः वर्तते। अतः अनयोः उभयोः प्रयोगयोः व्यवस्थया नाम नियमतः एव अयं प्रयोगः यदा अस्माकं ज्ञातः तदा संबोधनत्वेन तत्र प्रयोगः भवति, यदा अस्माकं राजात्वेन सः पदार्थः न ज्ञातः तदानीम् अस्माकं तेन रूपेण प्रयोगः न भवति, अपितु प्रथमान्तत्वेनैव। यद्यपि संबोधनविभक्ति अपि प्रथमा तथापि संबोधनसंज्ञा शून्यत्वेन तस्य अस्माकं प्रयोगः भवति। अतएव अनयोः या व्यवस्था वर्तते नियमतः यः प्रयोगः कुत्र कथं प्रयोगः करणीयः इति अस्माकं संगच्छते। इदानीं तत्र हे राम इति प्रयोगः कौमुदीग्रन्थे वर्तते। इदानीम् अस्माकम् आचार्येण अत्र किं लिखितं, राम मां पाहि इत्यादौ इति तस्य सर्वं वाक्यं क्रियायां परिसमाप्यते इति राद्धान्तात् राम मां पाहि इत्यत्र अस्माकं प्रयोगः वर्तते। अत्र संबोध्यः अस्माकं रामः, संबोध्यता अस्माकं रामे वर्तते। संबोध्यतावच्छेदको धर्मः अत्र रामत्वं। यदा रामत्वेन यदरूपावच्छिन्नत्वेन जानाति, रामत्वावच्छिन्न रामत्वेन रामं जानाति, अतः तेन रूपेण एव तत्र तस्य प्रयोगः भवति। अतः राम त्वं मां पाहि इति अस्माकं फलितार्थं भवति। तत्र रामपदार्थस्य त्वत्पदार्थे तथा च अस्माकं तस्य त्वत्पदार्थस्य क्रियायां तत्रैव अस्माकं या अस्मत्पदार्थः तस्यापि तत्रैव अन्वयः करणीयः भवति। तथा च इदानीं राम मां पाहि इत्यादि वाक्यस्थले स्वयमेव आचार्येण यतो संबोधनं नाम अभिमुखीकरणम्, अतएव संबोधन विभक्तिः अनुवादिका। स च अस्माकं राम इत्यत्र रामम् उद्दिश्य किं क्रियते, मत्कर्मकरक्षणं विधीयते। कीदृशः रामः, तदानीं संबोध्यः रामः। संबोध्यस्य पूर्वं लिखितः अर्थः अभिमुखीकरणं संबोधनं। मूले एव प्रथमा एव पंक्ति वर्तते लघुशब्दशेखरस्य अभिमुखीकरणं संबोधनम्। अभिमुखी भावः या वर्तते सा अस्माकं रामे तत्र विशेषणतया भाति। अतएव लिखन्ति अभिमुखी भवत् रामाद्युद्देशक। यतो हि लोट लकार वर्तते तर्हि अयं च अस्माकं लोट लकार प्रेरणादौ भवति इति कृत्वा लिङ्लोट इत्यादि शास्त्र प्रामाण्यात्। अतः प्रवर्तना विषयो। इदानीं किं करणीयम्, अभिमुखी भवत कं प्रति या संबोधयिता वर्तते तं प्रति अस्माकं अभिमुखी भव कावर्त भवेत् राम। तादृश अभिमुखी भवत राम उद्देश्यक। अभिमुखी भवत रामः उद्देश्य यस्यां प्रवर्तनायाम्, अर्थात् प्रवर्तनायां तदानीं राम अभिमुखी भवत रामोद्देशिका। या प्रवर्तना अभिमुखी भवत रामोद्देशिका चासौ प्रवर्तना अभिमुखी भवत रामोद्देशक प्रवर्तना कुंभद्भावे सति।
पुनः राभिमुखी भवत रामोद्देशक प्रवर्तनायाः या विषयः इति अभिमुखी भवत रामोद्देशक प्रवर्तना विषयः। कः वर्तते अस्माकं रक्षणं विषय शब्दः नित्यपुल्लिङ्गः रक्षणं लुडन्तं नपुंसकम् अतएव अत्र लिखन्ति अभिमुखी भवत रामोद्देशक प्रवर्तना विषयो रक्षणम् इति बोधानां शाब्दबोधः। कस्मात् वाक्यात् जायते राम मां पाहि इति वाक्यात् अस्माकम् एवं अर्थः सम्पद्यते। तथा च अत्र यदरूपावच्छिन्नस्य रामत्वावच्छिन्नस्य किं वर्तते सम्बोध्यता प्रतीयते। रामत्वावच्छिन्ने सम्बोध्यता प्रतीयते तदरूपावच्छिन्ने एव त्वं पदार्थस्य तत्र प्रयोगः अभेदेन तत्र प्रयोगा भवति। तथा च अस्माकं संबोधन विभक्त्यंत समान वचनकं समान विभक्त्यंतं त्वम् इत्यादि पदमपि तेन सा अभेदेन। तथा च तत्र संबोधन यद् वर्तते विभक्त्यंत तद समान वचनक समान विभक्त्यन्तम् अस्माकं युष्मत् पदार्थः तस्मिन् एव अभेदेन अन्वयो भवति। यद्यपि यत्र विधेयभूताया क्रिया यत्र न श्रूयते तत्रापि आनेया भवति। तथा च अस्य परम्परया तत्पदार्थेन सा रामपदार्थस्य अभेदेन अन्वयीकृते सति तस्य पुनः तद युष्मदर्थस्य निष्ठत्वसम्बन्धेन तत्र अस्माकं रक्षणे अन्वयीकृते सति अस्माकं तत्र किं भविष्यति तदर्थेन अभेदः पन्नः या अस्माकं सम्बोधनपदार्थः एवं च तदर्थस्य क्रियायाम् अन्वयः तदभिन्नाभिन्नस्य तदभिन्नत्वनियमात् एतावता सम्बोधनविभक्त्यन्तस्यापि क्रियायाम् अन्वयः। अतः सम्बोधनमपि अस्माकं किं वर्तते कारकपदेन संबोधनस्यापि अस्माकं ग्रन्थेषु प्रयोगः कृता वर्तते। एतन्मूलकोऽयं प्रवादः संबोधनविभक्तिः कारकविभक्तिः। यद्यपि संबोधन सूत्रं कारके इति सूत्रस्य अधिकारे न वर्तते तथापि क्रियायाम् अन्वितत्वात् अस्य संबोधनस्य कारकत्वव्यवहारः वर्तते। कारक अधिकार पठितत्वेन कारकत्वव्यवहारः खलु नास्ति। क्रियाजनकत्वेन क्रियायाम् अन्वितत्वाद् वा कारकत्वव्यवहारः। अतः प्रथम तत्र व्यापार मुख्य विशेषक शब्दबोधदृष्ट्या अत्र अस्माकम् आचार्येण राम मां पाहि इत्यादि स्थले अभिमुखी भवत रामाद्युद्देशक प्रवर्तना विषयो रक्षणम् इति अस्माकं शाब्दबोधः सम्पन्नः। तथा च एकं वाक्यमिदानीं लिखन्ति व्रजानि देवदत्त इत्यादौ जानीय इत्यादि शेषः बोध्यः। व्रजानि देवदत्त निघातो यत्र तथा सति समानवाक्ये युष्मदस्मदादेशाः भवन्ति तत्र निघातः अपि समानवाक्ये निघाता युष्मदस्मदादेशाः वक्तव्या। एकम् अस्माकं वार्तिकवचनं वर्तते। अत्र व्रजानि देवदत्त प्राप्तकाले लोट लकारः अत्र प्रयुक्ता वर्तते। अत्र यतोहि व्रजानि देवदत्त इति कथनेन अस्माकं संबोधनस्य फलं प्रवृत्ति निवृत्ति इति उक्ते इदानीं व्रजानि देवदत्त अनेन कथनेन को लाभः?
नापि अस्माकं देवदत्तः प्रवर्तते नापि निवर्तते तर्हि कथं व्रजानि देवदत्त इत्यत्र यः देवदत्त हे देवदत्त व्रजानि अहं व्रजानि इति को लाभः? तदानीं कथयन्ति आचार्याः जानीहि इति क्रियायाः अध्याहारः। यतोहि व्रजानि क्रियायाम् अस्माकं देवदत्तस्य नान्वयः वर्तते। व्रजानि अहम् एवं हे देवदत्त अनेन वाक्येन निराकाङ्क्ष शाब्दबोधः न जायते। अत्र अस्ति आकाङ्क्षा। आकाङ्क्षितम् इदम् अस्माकं वाक्यं वर्तते, निराकाङ्क्षितम् इदं खलु वाक्यं नास्ति। तर्हि कथं देवदत्तः प्रवर्तेत, कथं देवदत्तः निवर्तेत? अतः एव एतादृशस्थले एते वदन्ति। तथैव अस्माकं तत्र सम्बोधनविभक्त्यन्तस्य प्रयोगः कृतः वर्तते। अतः कथयन्ति यत्र विधेयभूताया क्रिया तस्याः क्रियायाः वाचकं यद् पदं तन्न श्रूयते। अतः तत्र जानी इत्यादि शेषः शेषाणां सः परित्यक्तः अनवधानतावशात् कश्चन व्रजानि देवदत्ते तद् वदति तस्य वक्तुः खलु तात्पर्यं वर्तते व्रजानि देवदत्त जानीहि इति कथयति। अर्थात अहं व्रजानि देवदत्त त्वं जानीहि इति अस्माकं वाक्यरचना। तस्यां जानीहि पदबोध्यायां क्रियायां कर्मतया अस्माकं अहं व्रजानि इति अन्वेति। तस्यां जानीहि क्रियायामेव अस्माकं त्वं पदार्थद्वारा अस्माकं देवदत्तोपि अन्वेति। तथा च अत्र इदानीं देवदत्तस्य जानीहि क्रियायाम् अन्वये कृते सति देवदत्तः प्रवर्ततेऽपि निवर्ततेऽपि। तत्र अस्माकं जानीहि क्रियायां यथा राम मां पाहि इत्यत्र राम त्वं मां पाहि इति वाक्यस्य स्वरूपं भवति। तत्र रामेतस्य अभेदेन युष्मदर्थे अन्वयः, युष्मदर्थस्य तत्र अस्माकं तिङर्थे अभेदेन अन्वयः, तिङर्थस्य तत्र अस्माकं क्रियायाम् अन्वयो भवति। तस्यां क्रियायामेव अस्माकं कस्य अस्मत्पदार्थस्यापि अन्वयो भवति। अत्र अस्माकं इदानीं व्रजानि देवदत्त इत्यत्र जानीहि यदा आगच्छति तदानीम् अस्माकं अहं व्रजानि त्वं देवदत्त हे देवदत्त त्वं जानी अहं व्रजानि। एतावता अहं व्रजानि यद्वर्तते अस्माकं तदेव कर्म अस्माकं। तस्मात् अस्माकं द्वितीया नागच्छति अहं व्रजानि इत्यतः। कुतः नागच्छति? वाक्यस्य अप्रातिपदिकत्वात्। धातु भिन्न प्रत्यय भिन्न प्रत्यांतदादि भिन्नत्वेपि अर्थवत्वेपि यत्र संघाते पूर्वभागापदं तस्य प्रातिपदिकसंज्ञा चेत्यादि समासस्य इति नियमेन अस्माकं तत्र तस्य व्रजानि अहम् एतस्य प्रातिपदिकसंज्ञा न भवति। प्रातिपदिकत्वाभावात् अहं व्रजानि यदस्माकं कर्म कस्य जानीहि क्रियायाः या जानी पदवाच्या क्रिया तस्याः क्रियायाः इदमस्माकं कर्म तस्यां क्रियायाम् अस्माकं त्वदर्थः अस्माकं कर्ता तस्मिन्नेव कर्तरि अभेदसम्बन्धेन संबोधन
पदबोध्या देवदत्तः अन्वेति एतावता देवदत्ताः कर्ता इत्युच्यते। तत्र ज्ञानं देवदत्तेन सम्पादनीयं वर्तते। किं विषयकं तदानीम् उच्यते अस्माभिः मदगमनविषयकः बोधा त्वया सम्पादनीया। अतः कथयन्ति व्रजानि, तस्मात् व्रजानि यद्यपि अस्माकं कर्म वर्तते तथापि तत्र अयोग्यत्वात् द्वितीया न आयाति। यतोहि प्राग् योग्यता कुतः न व्रजान् एतस्य प्रातिपदिकसंज्ञा नास्ति प्रत्यान्तदादित्वात्। अहं व्रजान् एतस्य प्रत्यान्तदादिभिन्नत्वेपि प्रत्ययभिन्नत्वेपि धातुभिन्नत्वेपि प्रातिपदिकत्वं नास्ति समासग्रहणकृत्यनियमात्। तस्मात् कथयन्ति अत्र व्रजानि देवदत्ता इत्यत्र यदस्माकम् अहं व्रजानि देवदत्तं जानीहि यद् कर्मत्वं भाति तत्र अस्माकम् असक्त्यैव कर्मत्वं भाति, आकाङ्क्षैव अत्र अस्माकं कर्मत्वं भाति इति एकः पक्षः। तत्र अहं व्रजानि त्वं जानीहि इमम् इति कृत्वा अध्याहृत्यपि केचन अस्माकं वदन्ति आचार्याः। इदानीं तदेव कथयति व्रजानि देवदत्त इत्यादौ अपि जानी इत्यादि शेषः। तदे अत्र आचार्याः लिखन्ति तत्र व्रजनस्य कर्मत्वात् देवदत्तस्य उद्देश्यत्वात् उभयोः समानवाक्यस्थत्वं। तात्पर्यं किमस्ति? निघातः करणीयः अनुदात्तः करणीयं वर्तते। कदा भवति समानवाक्ये निघात युष्मदस्मदादेशः वक्तव्या इति अस्माकं वार्तिकवचनम्। इदानीं व्रजानि देवदत्त अत्र अस्माकं व्रजनस्य कर्मत्वं, यद्यपि अत्र कर्मवाचकः कश्चन प्रत्ययः कर्मवाचिका कापि विभक्ति न दृश्यते, तथापि आकाङ्क्षया तत् कर्मत्वम् अस्माकम् आगच्छति। कुतः? यथा तस्य इदानीं झटिति मया उक्तं व्रजानि एतस्य प्रातिपदिकत्वं नास्ति, अहं व्रजानि एतस्य प्रातिपदिकत्वं नास्ति। प्रातिपदिकत्वाभावेपि कर्मत्वं भाति, प्रत्ययः नास्ति, तथापि आकाङ्क्षाबलात् अत्र कर्मत्वं भाति। अतएव अस्माकं विभक्तयः द्योतिका भवन्ति न वाचिकाः। तत्र व्रजनस्य अस्माकं यः वर्तते व्रजानि देवदत्त इत्यस्मिन् वाक्ये किं वर्तते? तत्र जानी क्रियायाम् अस्माकं ज्ञाधात्वर्थ ज्ञाने तत्र अस्माकं व्रजनस्य कर्मत्वात् अर्थात् कर्मत्वात् तात्पर्यं कर्मत्वेन अन्वयात् इति तात्पर्यं। कर्मत्वान्वितत्वात् कर्मत्वेन अन्वितत्वात् कस्य? व्रजनस्य इति कर्मत्वात् इत्यग्रे अन्वितत्वात् इति योजनीयं। व्रजनस्य कर्मत्वेन अन्वितत्वात् देवदत्तस्य तत्र अस्माकम् उद्देश्यतया अन्वयः। तर्हि एकस्मिन्नेव वाक्ये किमस्ति? एकस्य कर्मत्वेन अन्वयः, एकस्य उद्देश्यत्वेन ज्ञाततया संबोधनस्य जानीहि क्रियायामेव अन्वयः वर्तते इति कृत्वा एकस्मिन् वाक्ये समानवाक्यता आगता। समानवाक्यत्वात् व्रजानि देवदत्त तिङतिगन्तात् तिङन्तं निघन्यते इत्यादि वाक्येन निघातादिकं सिद्धं भवति। तदेव कथयन्ति। अतः एवं अत्र समानवाक्यत्वेन स्वरः अत्र सिद्ध्यति। निघातः नाम अनुदात्तः स्वरः ससिद्ध्यति। अत्र किञ्चित् वदामः किमस्ति अस्माकं यथा यत्र हे राम तदा पाहि किं खलु सर्वत्र लोडन्तपद लोडन्तस्यैव तिङन्तस्य अध्याहारः करणीयः
उत वा अस्माकं वर्तमानकालस्य वाचकस्यापि प्रत्ययस्य तद्घटितस्य पदस्य अन्वयः करणीयः। तदा केचन वदन्ति तस्माकं संबोधने लोडन्तस्य प्रयोगः, परन्तु कथयन्ति न एवं। यथा देवदत्त त्वं पंडितः इति वाक्यं वर्तते, तर्हि अत्र देवदत्त त्वं पंडितः असि वर्तते वर्तमानवाचकस्य लकारस्यैव तत् प्रयोगः भवति, अतः लोडन्तत्वे प्रयोगः कर्तव्यः इति अस्माकं नियमः नास्ति। अतः अस्मिन् वाक्ये स्वरस्य अस्माकं सिद्धिः भवति एकतिङ्वाक्यं, परन्तु अपरा अत्र एकः सन्देहः संशयः समागतः। इदानीं देवदत्तस्य उद्देश्यत्वेन व्रजनस्य कर्मत्वेन एकस्यां ज्ञाधात्वर्थक्रियायाम् अन्वये सत्यपि अस्मिन् किं कृतम् अस्माकम् एकतिङ्वाक्यमिति वर्तते। अस्माकम् एकतिङ्गे तस्य किं तात्पर्यम्? एकं तिङन्तं तिङ्पदेन प्रत्ययग्रहणे तदन्तग्राह्याः इति सिद्धान्तात् एकं तिङन्तं यस्मिन् वाक्ये तद्वाक्यम् एक तिङङ्कम् अथवा तिङ्वाक्यं विभाषेशात् विभाषा कप्रत्यय विकल्पेन एकतिङ्वाक्यं भवति। अतः एकतिङ्वाक्यम् इदानीं तु एकतिङ्नाम् एकं तिङन्तम्। अत्र व्रजानि देवदत्त त्वं जानीहि इत्यत्र तु द्वे तिङन्ते पदे इदानीं प्रयुक्ते कथम् एकतिङ्वाक्यं वाक्यमेव नास्ति, समानवाक्यं वाक्यं स्यात् तदा समानवाक्यं स्यात्। यदा समानवाक्यं स्यात् तदानीम् अस्माकं निघातस्य सिद्धिः स्यात्। इदानीं वाक्यमेव नास्ति, मूलमेव नास्ति, कुतः शाखा इति कृत्वा अयं खलु प्रश्नः। यतः वाक्यं स्यात् तदानीं समानवाक्यं भवेत्, तदनन्तरं तत्र निघातादिकं करणीयम् इति फलं भवेत्। इदानीम् एकतिङ्वाक्यमिति सिद्धान्तात् अत्र तिङन्तमे एकं तिङन्तं न वर्तते, अत्र तिङन्तद्वयेन भूयते इति कृत्वा अत्र कथं वाक्यत्वं तथा च वाक्यत्वमादाय निघातः तिङाति इति कृत्वा निघातस्य सिद्धीति कथम् इति मनसि निधाय इमां रेखताम् आदाय अस्माकम् आचार्या इदानीं विवरणं करोति। एकतिङ्वाक्यम् एतस्य लक्षणलक्षितस्य यद्वर्तते वाक्यम् एकतिङ् इति अस्माकं लक्षणं लक्षञ्च वाक्यं तादृश एकतिङ्नाम् एकतिङन्तं घटितं यद्वाक्यं तादृशं वाक्यं व्रजानि देवदत्त त्वं जानीहि इत्यत्र न संगच्छते। तदर्थम् इदानीं कथन् एकतिङ् एतस्य को अर्थः करणीयः? तर्हि एकशब्दास्माकं नानार्थकः, एको अन्यार्थे प्रधाने प्रथमे केवले तथा साधारणे समाने अल्पे संख्यायाञ्च प्रयुज्यते। तर्हि एकसमानार्थके समानवाक्यं, तर्हि समान इत्यत्र एकवाक्यम् एतस्य अर्थः भवति। एकं किं तावत् एको अन्यार्थे प्रधाने प्रथमे केवले तथा साधारणे समाने अल्पे एकं तिङन्तं प्रधानं यस्मिन् वाक्ये तदेकतिङ्वाक्यम् इति एकं विवरणम्। एकं तिङ्नां तिङन्तं प्रधानं यस्मिन् एकशब्दा प्रधानार्थकः, अर्थात् एकतिङ्नां प्रधानम् एकं तिङन्तं भवेत्, अप्रधानम् अपरः
तत्र अस्माकं तिङन्तपदबोध्यः अस्ति चेत् नास्ति कश्चन संदेहः। यथा अत्र व्रजानि देवदत्त त्वं जानी इत्यत्र एकं तिङन्तं प्रधानभूतं वर्तते जानीहि, तत्र प्रधानभूतं व्रजानि इति अस्माकं विशेषणीभूतं वर्तते। अतः एकं तिङन्तं प्रधानम् इति कृत्वा अस्य व्रजानि देवदत्तहम् इति त्वं जानी इति वाक्यस्य वाक्यत्वं सुरक्षितं भवति एकः खलु पक्षः। तथा च पश्य मृगो धावति इत्यत्रापि अनेनैव रीत्या अनया एव रीत्या अनेनैव रूपेण तत्रापि समाधिः भवद्भिर्बोधव्यः। तत्रापि अस्माकं तिङन्तद्वयं वर्तते, पश्य मृगो धावति, तत्र कथम् एकवाक्यत्वं? तदानीं तत्रापि धावति इत्यस्य कर्मत्वेन अन्वयो वर्तते दर्शनक्रियायाम् इति कृत्वा एकतिङवाक्यन्नां प्रधानम् एकं तिङन्तं तत्रापि वर्तते। तर्हि पश्य मृगो धावति इत्यादि वाक्यानामपि संरक्षणं भवति। एते अपि अस्माकं प्रयोगाः साधवा भवन्ति, साधुतां लभन्ते। अतः किं करणीयम्? एकतिङवाक्यम् इत्यस्य तदानीं व्याख्यानम् आगच्छति। श्रूयमाण एकतिङन्त इत्यर्था इति न दोषः। एकः कल्पामयः उक्तः, एकं तिङन्तं प्रधानं यस्मिन् तद एकतिङवाक्यम्। द्वितीयम् अस्माकम् आगच्छति श्रूयमाण एकं तिङर्था इति एकतिङवाक्यम् एतस्य अर्थः कृतः। तर्हि इदानीं व्रजानि देवदत्त इति उच्यमाने श्रूयमाणं नाम उच्चार्यमाणम्। अत्र उच्चार्यमाणा एकतिङर्थः, तदेव कदा श्रूयमाण एकतिङर्थस्तु उच्चार्य किं वर्तते? उच्चार्यमाणः अस्माकम् एकः एव अस्माकं वर्तते प्रयुक्तः क्रियावाचकं पदम् एकं प्रयुक्तं वर्तते इति कृत्वा अत्र व्रजानि देवदत्त इत्यत्र निघातस्य सिद्धिर्जायते, नास्ति यत्र कश्चन संदेहः इति कृत्वा एकः पक्षः इति कथयन्ति। तथा च एकतिङवाक्ये लक्षणेन लक्षितत्वात् निघातस्य प्रवृत्ति भवति। यतो एक श्रूयमाण एकतिङर्थ इत्यत्र कथयन्ति। यत्र अस्माकं तिङन्तं न श्रूयते पिण्डीम् इत्यादौ तदानीं वाक्कैकदेशन्यायेन किं बोधा तत्र स्वीकर्तव्या एकः कल्पः। अध्याहार पदार्थः पदाध्यारवादी मते तत्र पदस्य तत्र अध्यारः करणीयः। अर्थाध्यारमते तादृशस्य या शिष्यते सा लुप्यमानार्थाभिधा इति सिद्धान्तेन अन्यते एव शक्ति वर्तते। अतः तत्र पदस्य अध्याहारस्य पिण्डीम् इत्यादि स्थलेषु नास्ति आवश्यकता, तत्र एकवाक्यत्वं भवत्येव। एवञ्च एकतिङवाक्यम् इत्यस्य श्रूयमाण एकतिङर्थ इति न दोषः। कः न दोषः? अव्याप्तिरूपः न दोषः। इदानीम् अत्र एकवाक्यत्वेन भवितव्यमासीत्, परन्तु इदम् एकवाक्यत्वेन न भविष्यति। यदि इदानीं जानीहि क्रियायाः तत्र जानीहि क्रियावाचकपदस्य यदि यत्र अस्माकं प्रयोगः कृतः भवेत् तदानीम् अयं न भविष्यति इति कृत्वा एते वदन्ति। अतः अव्याप्तिरूपः दोषागता तिङन्तद्वयप्रयोगेण इदानीम् उच्यते तथा नास्ति।
अस्माकम् एकतिङ्वाक्यम् अस्य विवरणं द्वयम् उपलभ्यते। एकं तिङन्तं प्रधानम् उत वा एकतिङितः श्रूयमाणम् एकं तिङन्तम् इति उभयस्मिन् पक्षे अस्माकं प्रजानि देवदत्त इत्यादि स्थलेषु एकवाक्यता खलु भवति तत्र, तथा च तत्र अस्माकं स्वरादिकं सिद्धं निष्पन्नं भवति इति न दोषः। इदानीम् एते वदन्ति अस्माकं कथं तत्र अन्वयः करणीयः। इदानीम् उद्देशविधेयभावः देवदत्त उद्देश्य तत्र जानीहि इति क्रियाम् उद्देश्य अस्माकं व्रजान् एतस्य प्रयोगः करणीयः। तर्हि अत्र वाक्यार्थः कः इत्याकाङ्क्षायाम् अस्माकम् आचार्यः नागोजीभट्टः अत्र गजति उद्देशविधेयभावावाक्यार्थः। अत्र संबोधनस्थले उद्देशविधेयभावः वाक्यार्थः। यः अर्थः अपूर्वतया भासते स एव अर्थः वाक्यार्थः। प्रथमान्तार्थमुख्यविशेषक धात्वर्थम् इयं कथा अन्या। एतत्तु प्रत्ययेन वा धातुद्वारा उपस्थितं भवति, परन्तु एतस्मात् अतिरिक्तं यद् नवीनतया तत्र भाति सा नवीनो अयः अर्थागतः सः कुतः समागतः स एव अस्माकं नूतनतया यः अर्थः यद् पदेनापि न उपस्थितः तथापि तत्र वाक्यात् जायते सार्थः स एव वाक्यार्थः इति कृत्वा अत्र उद्देशविधेयभावः अस्माकम् अत्र वाक्यार्थः भवति। एवञ्च अभिमुखी भवनानुकूलव्यापारस्य कथम् अभिमुखी भवनानुकूलः व्यापारः एतावत्पर्यन्तम् अस्माकं प्रयोगः करणीयः। तादृशम् उद्देशविधेयभावः इदानीं वाक्यात् आगतः अभिमुखी भवनानुकूलव्यापारः एतस्य कुतः अन्वयः। तदानीम् असंबोधन विभक्त्यन्त शब्दप्रयोगरूपः अभिमुखी भवनानुकूलव्यापारः एतस्य किं तात्पर्यं। तदानीं स्वयं लिखति आचार्यः नागोजीभट्टः संबोधन विभक्त्यन्त शब्दप्रयोगा हे देवदत्त एतादृश हे राम एवं अभिमुखी भवनानुकूल अयमेव व्यापार। कहा हे देवदत्त इत्याकारक संबोधन विभक्त्यंत तया प्रयोगा भवति तस्य संबोधन विभक्त्यन्तस्य कुत्र अस्माकम् अन्वयः पाहि इति विधेयभूतक्रियायाम् अन्वयः भवति। भवति विधेयभूतायां क्रियायाम् अन्वयो वर्तते इति कृत्वा अस्याः अपि संबोधन विभक्तेरपि तत्र क्रियायाम् अन्वयः जातः। अतः इदमपि संबोधनमपि अस्माकं कारकपदेन कथ्यते गद्यते तदेव कथयन्ति संबोधन विभक्त्यन्त शब्दप्रयोगरूपः। व्रजान् इति कथयति प्रेषादिकाशब्दप्रासकालेषु इदं सूत्रं वर्तते। कस्मिन् अर्थे लोट्लकारा आशिषि वा अन्यस्मिन् वा कस्मिन् अर्थे वर्तते। तर्हि पैसादिगर्थ प्राप्तकालेषु सूत्रं वर्तते अष्टाध्याय्यां तेन सूत्रेण प्राप्तकाले लोट वर्तते। इदानीं गमनकालः प्राप्तः वर्तते, इदानीं गन्तुकामः वर्तते, अतः प्राप्तकाले लोट इति आज्ञा वर्तते। तकति हम व्रजानि जानीहि इत्यत्र तु विधिवाक्यम्। अतएव कथयति कथमत्र लोट्लकाराः विधिनिमन्त्रणामन्त्रण एतेषु अर्थेषु कुत्र अन्तर्भावः। अतः तदानीं विशेषसूत्रं स्मारयति
प्रैसातिगत प्राप्त कालेषु इदं सूत्र घटिकां भूतं प्राप्त काले इत्यंशं मात्रमत्र लिखितं वर्तते। अनेन सूत्रेण लोट लकारः कृतः तेन तादृशः अर्थः विध्यर्थरूप अर्थः अभानेऽपि प्राप्त काले लोट लकारः। एवं गच्छ इत्याद्याध्याहारे धिक् मूर्ख इत्यादौ प्रथमः। अस्माकं बहु इदं प्रसिद्धं स्थानं वर्तते यत्र धिङ् मूर्खः इति कथं धिङ् मूर्खं भवेत् धिग् योगे द्वितीया भवति परन्तु धिक् मूर्ख इति संबोधनम् इति कुतः? हे मूर्ख धिक् गच्छ इति तात्पर्यम् एतेषां। परन्तु कथयन्ति यत्र धिग्योगे तत्रापि मतद्वयं। केचन वदन्ति धिग्योगे भवति दिग्द्वितीयां वेदान्त तत्व अन्यत्रापि दृश्यते धिग्परयादिश लिखितमस्ति धिगु तस्यां कारिकायाम् उपसर्वतो इत्यादि घटिताया कारिका तस्यां कारिकायां धिगु कथयन्ति लिखितं सा धिग् वर्तते अत्र धिक् वर्तते एकः पक्षः कान्तः गकारान्तो वा। अतः धिग् योगे द्वितीया धिक् योगे न द्वितीया एकः कल्पः वर्तते। परन्तु अत्र किमस्ति उपपदविभक्तेः कारकविभक्तिर् बलीयसी इति सिद्धान्तात् अत्र अस्माकं कारकविभक्ति वर्तते संबोधन विभक्ति एवञ्च उपपदविभक्ति वर्तते द्वितीया विभक्तिः। द्वितीयां विभक्तिं प्रबाद्य कारकविभक्ति या वर्तते बलवती सा एव अस्माकम् अत्र खलु भवति एकः कल्पः। अतएव कल्पद्वयेन अत्र व्याख्यानोपलभ्यते। एकः धिक् इति धिग ककारान्त गकारान्तेन भेदः एकास्माकं यथा उपपदविभक्ते कारकविभक्तिर्बलीयसी इत्यादि सिद्धान्तेन वा अत्र करणीयः। तत् द्वौ अपि पक्षौ एताभ्यां पक्षाभ्यामपि अपरः अपि कश्चन पक्षः वर्तते। अतएव गच्छ इत्याद्याहारे यदा अध्याहारः करणीयः तदानीं क्रियायामन्वयः जाता। क्रियान्विते सति कारकत्वम् आगच्छति। कारकत्वात् अन्तरङ्गत्वात् बलवत्तन्नम् अन्तरङ्गत्वात् अस्माकं किं भवति प्रथमैव भवति द्वितीया न भवति। अतएव गच्छ इत्याद्याहारे धिग् मूर्ख इत्यादौ किं भवति अस्माकं द्वितीयैव भवति। अर्थात् असि इति पदाद्याहारं वा करणीयं। धिग् मूर्खत्वम् असि एवं कृत्वापि अत्र समाधानम् आचार्याः वदन्ति यदि अनध्याहारः न क्रियते अध्याहार मंत्र असि इत्यादि शब्दानाम् अनाध्यार पक्षे तद्धिक् शब्द योगे द्वितीया भवत्येव। तदानीम् आचार्यः लिखति अस्माकं नागेशः अनाध्याहारे तु यदा क्रियावाचकपदस्य उच्चरिता एव शब्दः प्रत्यायको भवति नानुच्चरितः इति सिद्धान्तात् तत्र क्रियायाः वाचकपदस्य अध्याहारः इति खलु न क्रियते तदानीम् अस्माकम् उपविभक्तेः कारकविभक्तिर्बलीयसीति परिभाषायाः प्रवृत्तिर्न भवेत् तदानीं द्वितीयैव भवितव्यम् अत्र। अतः अनाध्यारे तु द्वितीयैव भवति इति कृत्वा अनेन नागेशव्याख्यानेन भाति धिक् धिग् उभयोः ऐक्यं वर्तते नास्ति तत्र भेदः। अतः लिखति द्वितीयैव भवति अन्यथा किं स्यात् यदि गकारान्त ककारान्तेन भेदः क्रियते तर्हि द्वितीया यया कारिकया उच्यते तत्र अस्माकं धिग्परयादिषु लिखितं धिगु गकारान्तः शब्दः लिखितः अत्र धिग् मूर्खकारान्तः वर्तते अत्र कथं स्यात् द्वितीयेन प्राप्नोति अत्र आचार्येण लिखितमस्ति। अनेन वयं जानीमः धिक् एवञ्च
धिक् धिक् अनयोः मध्ये नास्ति कश्चन भेदः इति कृत्वा अनाध्यारेतु द्वितीयेवेति दिक्। इदानीम् अस्माकं कारकप्रकरणस्य यद्वर्तते प्रथमा नियमपक्षः एकं सूत्रं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा, द्वितीयम् अस्माकं संबोधने च। इदानीम् अस्माकं लघुशब्देन्दुशेखरस्य प्रथमा विभक्त्यर्थ संबोधने च सूत्रेण विहिताया प्रथमा एवञ्च प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा सूत्रेण या नियमेन विहिताया प्रथमा तयोः विवरणं सम्पन्नम्। इतोपि अग्रे आगच्छति प्रथमा तदानीं तदा वक्ष्यामः। तथा च पुनः अस्य संबोधने च सूत्रस्य तृतीयं व्याख्यानं करिष्यामः पश्चात्, यत्र नैयायिकानां कः पक्षः, शाब्दिकप्राचीनानां संबोधनविषये का मतिः, नव्यानां का मतिः, एवं मीमांसकानां कः पक्षः, एतत् सर्वं यथाकालम् अहं वक्ष्यामि इति प्रथमा तत् ब्रह्मार्पणमस्तु।